वृषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये नित्यानमद्विधि शिवादिकिरीटकोटिप्रत्युक्तदीप्तनवरत्नमहप्ररोहैः नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये विष्णोः पदे परम इत्युदितप्रशंसौ यौ मध्व उत्स इति भोग्यदयाप्युपातौ भूयस्ततेति तव पाणितलप्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणम् व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये मन्मूर्ध्निकालीयपने विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनाम् चित्तेऽप्यनन्यमनसाम् सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये अम्लानहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखरा